श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे अष्टादशः सर्गः। मरुत्तविजयः। प्रविष्टायां हुताशं तु वेदवत्यां स रावणः पुष्पकं तु समारुह्य परिचक्राममेदिनीम्। ततो मरुत्तं नृपतिं यजन्तं सह दैवतैः उसेरबीजम् आसाद्य ददर्श स तु रावणः। संवर्तो नाम ब्रह्मर्षिः साक्षात् भ्राता बृहस्पतेः याजयामास धर्मज्ञः सर्वैर्देवगणैर्वृतः। दृष्ट्वा देवास्तु तद्रक्षः वरदानेन दुर्जयं तिर्यग्योनिं समाविष्टाः तस्य दर्शनभीरवः। इन्द्रो मयूरः संवृत्तः धर्मराजस्तु वायसः कृकलासो धनाध्यक्षः हंसश्च वरुणोऽभवत्। अन्येष्वपि गतेष्वेवं देवेश्वरि निषूदन रावणः प्राविशद्यज्ञं सारमेय इवाशुचिः। तं च राजानमासाद्य रावणो राक्षसाधिपः प्राह युद्धं प्रयच्छेति निर्जितोऽस्मीति वावद। ततो मरुत्तो नृपतिः को भवानित्युवाच तम् अपहासं ततो मुक्त्वा रावणो वाक्यमब्रवीत्। अकुतूहलभावेन प्रीतोऽस्मि तव पार्थिव धनदस्यानुजं यो मां नावगच्छसि रावणम्। त्रिषु लोकेषु कोऽन्योऽस्ति यो न जानाति मे बलम् भ्रातरं येन निर्जित्य विमानम् इदमाहृतम्। ततो मरुत्तः स नृपः तं रावणमथाब्रवीत्। धन्यः खलु भवान् येन ज्येष्ठो भ्राता रणे जितः। न त्वया सदृशः श्लाघ्यः त्रिषु लोकेषु विद्यते नाधर्मसहितं श्लाघ्यं तल्लोकं प्रति संहितम्। कर्म दौरात्म्यकं कृत्वा श्लाघ्यसे भ्रातृनिर्जयात्। कं त्वं प्राक् केवलं धर्मं चरित्वा लब्धवान् वरं श्रुतपूर्वं हि न मया भाषसे यादृशं स्वयम्। तिष्ठेदानीं न मे जीवन् प्रतियास्यसि दुर्मते अद्य त्वां निशितैर्बाणैः प्रेषयामि यमक्षयम्। ततः शरासनं गृह्य सायकांश्च नराधिपः रणाय निर्ययौ क्रुद्धः संवर्तो मार्गमावृणोतु। सोऽब्रवीत् स्नेहसंयुक्तं मरुत्तं तं महान् ऋषिः श्रोतव्यं यदि मद्वाक्यं सम्प्रहारो न ते क्षमः। माहेश्वरमिदं सत्रम् असमाप्तं कुलं दहेत् दीक्षितस्य कुतो युद्धं क्रोधित्वं दीक्षिते कुतः
संशयश्च जये नित्यं राक्षसश्च सुदुर्जयः स निवृत्तो गुरोर्वाक्यात् मरुत्तः पृथिवीपतिः विसृज्य सशरं चापं स्वस्थो मखमुखोऽभवत्। ततस्तं निर्जितं मत्वा घोषयामास वै शुकः रावणो जयतीत्युच्चैः हर्षान्नादं विमुक्तवान्। तान् भक्षयित्वा तत्रस्थान् महर्षीन् यज्ञमागतान् वितृप्तो रुधिरैस्तेषां पुनः सम्प्रययौ महीम्। रावणे तु गते देवाः सेन्द्राश्चैव दिवौकसः ततः स्वां योनिमासाद्य तानि सत्त्वानि चाब्रुवन्। हर्षात् तदा ब्रवीदिन्द्रः मयूरं नीलबर्हिणं प्रीतोऽस्मि तव धर्मज्ञा भुजङ्गाद्धिनते भयम्। इदं नेत्रसहस्रं तु यत्त्वद्बर्ह्ये भविष्यति वर्षमाणे मयि मुदं प्राप्स्यसे प्रीतिलक्षणाम्। एवमिन्द्रो वरं प्रादात् मयूरस्य सुरेश्वरः नीलाः किल पुरा बर्हाः मयूराणां नराधिपा सुराधिपाद्वरं प्राप्य गताः सर्वेऽपि बर्हिणः। धर्मराजो ब्रवीद्राम प्राग्वंसेवाय संस्थितं पक्षिंस्तवास्मि सुप्रीतः प्रीतस्य वचनं शृणु। यथान्यैर्विविधैर्रोगैः पीड्यन्ते प्राणिनो मया तेन ते प्रभविष्यन्ति मयि प्रीतेन संशयः। मृत्युतस्ते भयं नास्ति वरान्मम विहङ्गमः यावत् त्वां न वधिष्यन्ति नरास्तावत् भविष्यसि। ये ते मद्विषयस्था वै मानवाः क्षुद्भयार्दिताः त्वयि भुक्ते तु तृप्तास्ते भविष्यन्ति सबान्धवाः। वरुणस्त्वब्रवीद्धंसं गङ्गातोयविहारिणं श्रूयतां प्रीतिसंयुक्तं वचः पत्ररथेश्वर। वर्णो मनोहरः सौम्य चन्द्रमण्डलसन्निभः भविष्यति तवोदग्रः शुद्धफेन समप्रभः। मच्छरीरं समासाद्य कान्तो नित्यं भविष्यसि प्राप्यसे चातुलां प्रीतिं ये तन्मे प्रीतिलक्षणम्। हंसानां हि पुरा राम नीलवर्णः स पाण्डुरः पक्षा नीलाग्रसंवीताः क्रोडाः शष्पाग्रनिर्मलाः। अधा ब्रवीद्वैश्रवणः कृकलासं गिरौ स्थितं हैरण्यं सम्प्रयच्छामि वर्णं प्रीतस्तवाप्यहम्। सद्रव्यं च शिरो नित्यं भविष्यति तवाक्षयम्। एष काञ्चनको वर्णः मत्प्रीत्या ते भविष्यति एवं दत्त्वा वरांस्तेभ्यः तस्मिन् यज्ञोत्सवे सुराः निवृत्ताः सह राज्ञा ते पुनः स्वभवनं गताः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये
आदिकाव्ये उत्तरकाण्डे 18 सर्गः।